त्वं हि ब्रह्मैव साक्षात् परमुरुमैमन्नक्षराणामकारः तारो मन्त्रेषु राज्ञां मनुऋषि मुनिषु त्वं भृगुर्नारदोऽपि प्रह्लादो दानवानां पशुषु च सुरभिः पक्षिणां वैनतेयो नागानामश्चनन्तस्तुरसरिदपि च स्रोतसां विश्वमूर्ते ब्रह्मण्यानां बलिस्त्वं क्रतुषु च तपयज्ञोऽसि वीरेषु पार्थः भक्तानामुद्धवस्त्वं बलमसि बलिनां धाम तेजस्विनां त्वं नास्त्यन्तस्त्वद्विभूतेर्विकसदतिशयं वस्तु सर्वं त्वमेव त्वं जीवस्त्वं प्रधानं यदिह भवतु ते तन्न किञ्चित् प्रपञ्चे धर्मं वर्णाश्रमाणां श्रुतिपथविहितं त्वत्परत्वेन भक्त्या कुर्वन्तोऽन्तर्विरागे विकसति शनकैः सन्त्यजन्तो लभन्ते सत्तास्फूर्तिप्रियत्वात्मकमखिलपदार्थेषु भिन्नेष्वभिन्नं निर्मूलं विश्वमूलं परममहमिति त्वद्विबोधं विशुद्धम् ज्ञानं कर्मापि भक्तिस्थितयमिह भवत्प्रापकं तत्र तावत् निर्विण्णानामशेषे विषयैः भवेत् ज्ञानयोगेऽधिकारः सक्तानां कर्मयोगस्त्वयि विनिहितो ये तु नात्यन्तसक्ताः नाप्यत्यन्तं विरक्तास्त्वयि च धृतरसा भक्तियोगोऽहमीशाम् ज्ञानं त्वद्भक्ततां वा लघुसुकृतवशान्मर्त्यलोके लभन्ते तस्मात् तत्रैव जन्म स्पृहयति भगवन्नाकगो नारको वा आदिष्टं मां तु दैवाद्भवजलनिधिपोतायिते मर्त्यदेहे त्वं कृत्वा कर्णधारं गुरुमनुगुणवातायितस्तारयेथा अव्यक्तं मार्गयन्तः श्रुतिभिरपि नयैकेवलज्ञानलुब्धाः क्लिश्यन्तेतीव सिद्धिं बहुतरजनुषामन्त एवाप्नुवन्ति दूरस्थः कर्मयोगोऽपि च परमफलेनन्वयं भक्तियोगः त्वामूलादेव हृद्यत्वरितमयि भवत्प्रापको वर्धतां मे ज्ञानायैवाति यत्नं मुनिरपवदते ब्रह्मतत्त्वं तु शृण्वन् गाढं त्वत्पादभक्तिं शरणमयर्यस्तस्य मुक्तिकराग्रे त्वध्याने तीरः तुल्या पुनरसुकरता चित्तचाञ्चल्यहेतो अभ्यासादाशु शक्यं तद्विवशयितुं त्वत्कृपाचारुराभ्याम् निर्विण्णः कर्म मार्गे खलु विषमतमे त्वत्कथादौ च गाढम् जातश्रद्धोऽपि कामानैः भुवनपते नैव शक्नोमि हातुम् तद्भूयो निश्चयेन त्वयि निहितमना दोषबुद्ध्यापजस्तान् उष्णेयां भक्तिमेव त्वयि हृदयगते मन्सु नङ्क्ष्यन्ति सङ्गा कश्चित् क्लेशार्जितार्थक्षयविमलमतिनुद्यमानो जनौकये प्रागेवं प्राह विप्रो न खलु मम जनः कालकर्मग्रहा वा चेतो मे दुःखहेतुस्तदयगुणगणं भावयत् सर्वकार्येते युक्त्वा शान्तो गतः स्वां मम च कुरु विभो तादृशीं चित्तशान्तिम्
ऐलः प्रागुर्वशीं प्रत्यतिविवशमनः सेवमानश्चिरं ताम् गाढं निर्विद्य भूयो युवति सुखमिदं क्षुद्रमेवेति गायन् त्वद्भक्तिं प्राप्य पूर्णसुखतरमतरत्तद्वदुद्धूतसङ्गम् भक्तोत्तंस्तं क्रिया मां पवनपुरपते हन्त मेरुन्धिरोगान्